नमो नमः। ओम तेजस्विनावधीतमस्तु। सांगली शिक्षण संस्थायाः यूट्यूब इति अंतर्जाल केंद्रे सर्वेषां स्वागतम्। संस्कृत भाषा चयनार्थं सर्वेषां अभिनंदनम्। अद्य वयम् संस्कृत विषयस्य प्रथमः पाठः पठामः। पाठः अस्ति चतुर्थ पृष्ठांके परिचयः। परिचयः नाम किम्? पशुपक्षीणां, व्यक्तीनां, बहवः नामानि सन्ति। नामानि नाम प्रथमः परिचयः। यथा अहं विनायकः। विनायकः इति पदं परिचय दायकम् अस्ति। अतः परिचयः व्यावहारिक संस्कृते प्रारंभिक स्तरे महत्वपूर्णः अंशः अस्ति एषः। पाठ्यपुस्तके पश्यत सर्वे, प्रथमं वाक्यम् अस्ति अहं छात्रः। एकः छात्रः वदति अहं छात्रः। अहं नाम मातृभाषायां मी इति अर्थः अस्ति। सः वदति अहं छात्रः। तदनन्तरं सः स्वस्य नाम वदति। मम नाम राहुलः। अधुना अत्र व्याकरणस्य एकः अंशः अस्ति। पुल्लिङ्गशब्दानां प्रथमा विभक्तेः एकवचनार्थं शब्दस्य अग्रे विसर्गस्य निर्देशः आगच्छति। यथा देव देवः, राम रामः इति प्रकारे। सः वदति मम नाम राहुलः। अन्य छात्राः वक्तुं शक्नुवन्ति यथा मम नाम शरदः, मम नाम नितीनः, मम नाम शार्दूलः। अग्रे सः वदति मम माता विदुला। विदुला स्त्रीलिङ्गशब्दः अस्ति। प्रथमा विभक्तेः निर्देशार्थं वा प्रथमा विभक्तेः प्रकटीकरणार्थं कोऽपि परिवर्तनस्य आवश्यकता नास्ति। यथा विदुला परिवर्तनं न भवति। माला, कविता, बालिका, शाला, पाठशाला, एते अन्ये शब्दाः केचन स्त्रीलिङ्गे। अग्रे सः वदति मम पिता सुरेशः। सुरेशः इति पुल्लिङ्गशब्दः अस्ति। अतः शब्दस्य अग्रे विसर्गः आगच्छति। पुल्लिङ्गनामस्य कृते शब्दस्य अग्रे विसर्गस्य निर्देशः आवश्यकः। अधुना सः किं वदति? सः वदति त्वं छात्रा। त्वं नाम मातृभाषायां तु इति। त्वं छात्रा, छात्रा एतत् स्त्रीलिङ्गपदम्। छात्रः पुल्लिङ्गे, छात्रा स्त्रीलिङ्गे। अग्रे सः वदति त्वं राधा। राधापदे परिवर्तनम् अस्ति वा? कोऽपि परिवर्तनं नास्ति। राधा इत्येव प्रथमा विभक्तेः पदम्। त्वं राधा इति सः वदति। परिचयस्य आवश्यकता व्यवहारे अस्ति। केचन अन्यानि उदाहरणानि वयं पश्यामः। भगवान् रामस्य उदाहरणं गृह्णामि। मम नाम रामः।
मम माता नाम कौसल्या। कौसल्या स्त्रीलिंग शब्दः अस्ति, परिवर्तनं नास्ति। अग्रे सः वदति मम पिता दशरथः, पुल्लिंग शब्दः, अतः दशरथ इति मूल शब्दस्य अग्रे विसर्गः आगच्छति। प्रथमा एकवचनम् अस्ति, अतः दशरथः। भगवान श्री कृष्णस्य परिचयः कथं भवेत्? भगवान कृष्णः वदति मम नाम कृष्णः, मम माता देवकी। दीर्घ ईकारान्त शब्दः अस्ति, परिवर्तनं नास्ति। अग्रे सः वदति मम पिता वसुदेवः। एतत् प्रकारेण सर्वे स्वस्य परिचयः दातुं शक्नुवन्ति संस्कृतभाषायाम्। अस्ति वा सुगमा संस्कृतभाषा? अग्रे अन्यः एकः अंशः अस्ति, अत्र एतत् सर्वनामस्य तथा तत् सर्वनामस्य प्रथमा विभक्तेः परिचयः। एतत् सर्वनामे पुल्लिंगे एषः एतत् पदम् अस्ति, तथा स्त्रीलिंगे एषा इति पदम् अस्ति। तत् सर्वनामस्य पुल्लिंगे सः इति पदम् अस्ति, स्त्रीलिंगे सा इति पदम् अस्ति। मातृभाषायां अर्थाः फलके दृश्यन्ते। एषः नाम हा, एषा नाम ही, सः नाम तु, सा नाम ती। व्यवहारे सर्वनामानां प्रयोगः कथं करणीयः, तद्विषये अग्रे मार्गदर्शनम् अस्ति। अत्र प्रतिमा दृश्यते पाठ्यपुस्तके। प्रतिमायाम् अङ्गुलिनिर्देशः अस्ति, तदा एतत् सर्वनामस्य प्रयोगः। यदा अङ्गुलिनिर्देशः प्रतिमायाः बहिः अस्ति, तदा तत् सर्वनामस्य निर्देशः अस्ति। यथा एषः अथर्वः, एषा राधा वा एषा रमा। बालकः दूरे अस्ति चेत् तत् सर्वनामस्य प्रयोगः भवति। यथा सः दीपेशः, सा श्रेया। अन्यानि कानि उदाहरणानि वयं पश्यामः। एषा मापिका, मापिका मम मत्समीपे अस्ति। यदा मापिका दूरे गच्छति, तदा अहं वदामि सा मापिका। एषा लेखनी, लेखनी मत्समीपे मम समीपे अस्ति। यदा लेखनी दूरे गच्छति, तदा अहं वदामि सा लेखनी। एतानि स्त्रीलिङ्गशब्दानाम् उदाहरणानि। एषा घटी, घटी दूरे गच्छति चेत् सा घटी। एषा पुनः पूरणी, सा पुनः पूरणी। अधुना पुल्लिङ्गशब्दः। एषः चमसः, एषः चमसः। चमसः मम समीपे अस्ति, अतः अहम् एतत् सर्वनामस्य प्रयोगः करोमि। चमसः दूरे गच्छति चेत् सः चमसः। वस्तुः यदा दूरे अस्ति, तदा तत् सर्वनामस्य प्रयोगः आवश्यकः। एषः सुधाखण्डः, मम समीपे अस्ति।
यदा दूरे अस्ति चेत् सः सुधाखण्डः। एतानि कानि अन्यानि उदाहरणानि सन्ति। पाठस्य महत्वपूर्ण अंशः अस्ति पुल्लिङ्गे एतत् तत् सर्वनामस्य प्रयोगः प्रथमा विभक्तेः परिचयः एकवचनस्य तथा पुल्लिङ्गशब्दस्य प्रथमा एकवचनस्य व्यावहारिक उपयोगः तथा स्त्रीलिङ्गशब्दानां प्रथमा विभक्तेः एकवचनस्य प्रयोगः। एते व्याकरणस्य अंशाः अस्मिन् पाठे दृश्यन्ते। अन्यानि उदाहरणानि गृहीत्वा वा स्वस्य स्वस्य परिचयं दत्त्वा छात्राः अधिकाधिक प्रयोगेन भाषा सौष्ठवं वर्धितुं शक्नुवन्ति। भाषायाः प्रयोगेन संस्कृतभाषा सुगमा भविष्यति। इत्यलं धन्यवादः।